सुदेवाय ॐ श्रीकृष्णपरमात्मने नमः आलोक्यशैलोद्धरणादिरूपं प्रभावमुच्चैस्तवगोपलोगा विश्वेश्वरं त्वाम् अभिमत्य विश्वे नन्दं भवल् जातकमन् गर्गोदितो निर्गदिदो निजाय वर्गाय तावेन तव प्रभाव पूर्वाधिकस्त्वय्यनुरागयेषाम् अयधिष्ठतावल्ब्यहुमानभार ततोऽपमानोदितत्त्वबोध सुराधिराज सह दिव्यगम्य उपेत्य तुष्टावस नष्टगर्व पृष्ट्वा पदाब्जं मणिमौलिनादे स्नेहस्रुदैस्त्वां सुरभिपयोभिर्गोविन्दनामाङ्गितमभ्यषिञ्जल् ऐरावदोपाहृददिव्यगङ्गापाधोऽभिरिन्द्रो बिजजातहर्ष जगत्रयेसे त्वयि गोकुलेशे तथाभिषिक्ते शिक्ते सज गोपवाडा नागे वि वैगुण्ठपदेप्यलभ्याम् श्रियम् प्रपेदे भवद प्रभावा कदाचिदन्तयमुनम् प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेदुमगापुरीम् त्वं तां वारुणीम् कारणमर्त्यरूपा ससम्भ्रमं तेन जलाधिपेन प्रपूरिदस्त्वं प्रतिगृह्यतादम् उपागतक्षणमात्मगेहम् पितावदत्तच्छदम् निजेभ्य हरिं विनिच्छित्य भवन्दमेदान् भवल्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमम् पदम् तद्दुरापमन्यैस्वमतीदृशस्तान् स्फुरल्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरम् निमग्ना खलु गोपसङ्घा त्वयैव भूमन् पुनरुद्धृतास्ते करवदरवदेवम् देवपुत्रावतारे परपदमनवाप्यं दर्शितं भक्तिभाजा